सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। किञ्चन गुरुकुलं तत्र कश्चन शिष्यः पठति स्म। तदीयाम् अध्ययनशीलतां सेवाभावं च दृष्ट्वा सन्तुष्टः गुरुः गुरुकुलात् निर्गमनकाले तस्मै एकं दिव्यं दर्पणं दत्तवान्। पुरतः स्थितस्य जनस्य मनोभावान् दर्शयितुं सामर्थ्यम् आसीत् तस्य दर्पणस्य। एतस्य प्राप्त्या सः शिष्यः नितरां सन्तुष्टः। तस्य सामर्थ्यस्य परीक्षणं कर्तुम् इच्छन् सः आदौ तं दर्पणं गुरोः पुरतः गृहीतवान्। तत्र मोहाहङ्कारक्रोधादयः तेन लक्षिताः। सः तु गुरुं दुर्गुणरहितं महात्मानं मन्यते स्म। गुरौ मोहादीनां दर्शनात् सः महान्तं खेदं प्राप्नोत्। ततः सः केषाञ्चित् मित्राणां पुरतः तं दर्पणं गृहीतवान्। तत्र अपि बहवः दुर्गुणाः तेन दृष्टाः। ततः सः मातापित्रोः पुरतः तं दर्पणं गृहीतवान्। तत्रापि केचन दुर्गुणाः दृष्टाः एव। एतस्मात् सः नितरां खिन्नः। सः गुरुकुलं गत्वा गुरुं स्वस्य अनुभवं निवेद्य अवदत्, गुरुवर्य, दुर्गुणानां मध्ये एव मया स्थीयते इति तु महतः दौर्भाग्यस्य विषयः इति। तदा गुरुः तं दर्पणं शिष्यस्य मुखस्य पुरतः गृहीतवान्। तत्र तु रागद्वेषाहङ्कारक्रोधादयः बहवः दुर्गुणाः दृष्टाः। एतस्य अवगमनात् शिष्यः आश्चर्येण स्तब्धः। तदा गुरुः उक्तवान्, वत्स, स्वस्य पुरतः दर्पणं गृहीत्वा स्वीयान् दुर्गुणान् ज्ञात्वा तेषाम् अपसारणाय प्रयासः करणीयः भवता इति उद्देशेन मया भवते अयं दिव्यदर्पणः दत्तः आसीत्। किन्तु भवान् तु अन्येषां दुर्गुणानां दर्शने एव तत्तावधानः जातः। यदि स्वस्य दुर्गुणानां ज्ञाने आदौ एव भवता अवधानं दत्तं स्यात् तर्हि एतावता भवतः स्वभावस्य परिष्कारः महता प्रमाणेन अभविष्यत्। इतः परं वा स्वस्य दुर्गुणानां ज्ञाने अपसारणे च अवधानं भवतु भवतः इति। एतस्य श्रवणात् लज्जितः शिष्यः तस्मात् एव दिनात् आरभ्य स्वस्य दुर्गुणानाम् अपसारणे बद्धदारः जातः।